श्री परमात्मने नमः। अतः चतुर्थोध्याय। चतुर्थोध्याय का प्रधान विषय है श्लोक 1 से 18 तक सगुण भगवान का प्रभाव और निष्काम कर्म योग का विषय। श्लोक 19 से 23 योगी महात्मा पुरुषों के आचरण और उनकी महिमा। श्लोक 24 से 32 फल सहित पृथक पृथक यज्ञों का कथन। श्लोक 33 से 42 ज्ञान की महिमा। ओम नारायण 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 नारायण। श्री परमात्मने नमः। श्री भगवान वाच इमं विवस्वते योगं प्रोक्तवान् अहम् अव्ययम् विवस्वानमन्वे प्राह मनु इक्ष्वाके अब्रीतः एवं परंपरा प्राप्तम् इमं राजश्री विदु स कालेन इह महता योगः नष्ट परन्तप सह एव अयं मया ते अद्य योगः प्रोक्तः पुरातनः भक्तः असि मे सखा च इति हस्यं हि एतत् उत्तमम्। अर्जुनवाच अपरं भवतः जन्म कर्म जन्म विवस्वतः कथम् एततु विजानीयाम त्वम् आदि प्रोक्तवान् इति। श्री भगवान् वाच बहूनि मे व्यतीतानि जन्मानि तव च अर्जुन तानि अहम वेद सर्वाणि न त्वं वेद परन्तप। अज अभीशन अव्यज्ञातमा भूतानाम् ईश्वर अभीशनः प्रकृतिं स्वाम अधिष्ठाय संभवामि आत्माया यदा यदा हि धर्मस्य गलानि भवति भारत अभ्युत्थानम् अधर्मस्य तदा आत्मानः सृजामि अहम् परित्राणाय साधूनां विनाशाय च दुष्कृताम् धर्म संस्थापनार्थ संभवामि युगे युगे जन्म कर्म च मे दिव्यम् एवं च वेति तत्त्वतः त्यक्त्वा देहं पुनः जन्म न एति माम एति स अर्जुन। वितराग भय क्रोधा मन्नमयाः माम उपाश्रिताः बहवः ज्ञान तपसा पूताः मदावम् आगता ये यथा माम प्रपद्यन्ते तान् तथा एवं भजामि अहम् मम वर्तुम् अनुवर्तते मनुष्याः पार्थ सर्वशः कांगतः कर्मणाम सिद्धिं यजन्ते इह देवता क्षिप्रं हि मानुषे लोके सिद्धिः भवति कर्मजा। चातुर्ण्यवर्णं मया सृष्टं गुणकर्मा विभागस्य तस्य कर्तारम् अपि माम विद्धि अकर्तारम् अव्ययम् न माम कर्माणि लिम्पति तमे कर्म फले स्पृहा इति मामयः अभिजानाति कर्म भी न स बन्ध्यते एवं ज्ञात्वा कृतं कर्म पूर्वे अपि मुमुक्षुमि कुरु कर्म एवं तस्मात् त्वं पूर्वे पूर्वं कृत। किमः कर्म किम् अकरम् इति कव्यः अपि अनमोहिताः तत्ते कर्म प्रवक्ष्यामि यत् ज्ञात्वा मोक्ष्यसे असुमात् कर्मणं हि अपि बोधल्यं बोधवयं च विकरणम् अकरणं च बोधयं गहना कर्मण्यः गतिः कर्मणि अकर्म च पश्यते अकर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्त कुतस्त कर्म कृत। अस्य सर्वे समारंभाः काम संकल्प वर्जिताः ज्ञानादिगत कर्मणां तं बाहु पंडितं बुधाः त्यक्त्वा कर्मफलासंगं नित्यतृप्त निराश्रः कर्माणि अविप्रतम् अपि न एव किंचित् करोति स निराशीः यत चित्तात्मा व्यक्त सर्वपरिग्रह शरीरं केवलं कर्म कुर्वन् आपनोति कल्विषम् यदच्छा लाभ संतुष्ट द्वन्द्वातीत विमत्सरः समः सिद्धो असिद्धोऽथ कृत्वा अपि न निवृत्यते। तत्संगस्य मुक्तस्य
ज्ञानावस्थितचेतसः यज्ञाः आचरतः कर्म समग्रं प्रविलीयते। ब्रह्म अपर्णं ब्रह्म हि वि ब्रह्मागि ब्रह्मणा उदं ब्रह्म एव तेन गन्तव्यं वरं कर्म समाधिना देवम् एवम् अप्रेयगं योगिनं पर्यपासते। ब्रह्मागनो अपरे अहं यज्ञेन एव अपूजुहति। श्रोत्रादीनि इन्द्रियाणि अनेसैमघाग्निषु जुहति शब्दादीन विश्यान अन्ये इन्द्रियाराग्निषु जुजुहति। सर्वाणि इन्द्रियकर्माणि प्राणकर्माणि च अपरे आत्मसंयम योगाग्रो जुहुति ज्ञानदीपति। द्रव्ययज्ञाः तपोयज्ञाः योगयज्ञाः तथा अपरे स्वाध्याय ज्ञान यज्ञ च यतः संसितव्रता। अपाने जुहति प्राणं प्राणे अपानं तथा अपरे प्राणापनगति रुद्रवा प्राणायाम परायणा अपरे निहताहाराः प्राणान् प्राणेषु जुहति सर्वे अपि एते यज्ञविदः यज्ञक्षपीत कल्मषाः यज्ञशिष्टामृतभुजः यान्ति ब्रह्म सनातनं न अयं लोकः अस्ति अयज्ञस्य कूतः अस्य कुरुसतम्। एवं बहुविधाः यज्ञा वितता ब्रह्मणे मुखे कर्मजान् विद्धिहतान् सर्वान् एवं ज्ञात्वा विमुक्ष्यसि। श्रेयान् द्रव्यमयात् यज्ञात् ज्ञान यज्ञः परन्तपः सर्वं कर्म अखिलं पार्थ ज्ञाने परिसमाप्यते। तत्विदेह प्रणिपातेन परिप्रश्नेन सेवया उपदेक्यन्ते ते ज्ञानं ज्ञानिं तत्त्वदर्शिनम्। यत् ज्ञात्वा न पुनः मोहम् एवं यास्यसि पाण्डवः येन भूतानि अशेषणे द्रव्यस्यसि आत्मनि अथोऽसमयि। अपि चेत् असि पापेम्य सर्वेम्य पापकृतं सर्वं ज्ञानष्ठेन एव वृजिनं सन्तरिष्यसि। यथा एतांस समदि अग्नि भस्मसात कुरुते अर्जुन ज्ञानाग्नि सर्वकर्माणि भस्मसात कुरुते तथा न हि ज्ञानेन सदृशं पवित्रम् इह विद्यते ततस्यं योग संसिदं कालेन आत्मनि विन्दति। श्रद्धावान् लभते ज्ञानं तत्परः सैन्त्रिदीय ज्ञानं लब्धा परं शान्तिम् अविरेग अभिगच्छति। अज्ञः च अस्यादान च संस्यात्मा विन्यसति न अयकलोके अस्ति न परः सुखं संशयात्मन्। योग संन्यस्त कर्माणा ज्ञानसची संशयः आत्मतन्न च कर्माणि निबधन्ति धनञ्जय। तस्मान् अज्ञानसम्भूतं हतस्थं ज्ञानसिना आत्मनः छित्त्वा एनं संशयं योगम् उत्तिष्ठ भारत। ओम तत्सदिति श्रीमद्भगवद्गीता सुपनिषदु ब्रह्म विद्याय योग शास्त्रे श्रीकृष्ण अर्जुन संवादे ज्ञान कर्मण संन्यास योग नामो चतुर्थोऽध्याय। ओम हरि ओम तत्सत् हरि ओम तत्सत् हरि ओम तत्सत्। नारायण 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 नारायण।